भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते प्राप्ते सन् निहिते मरणे नहि नहि रक्षति दुःखयकरणे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुस्तदपि न मुञ्चत्याशावायुः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते अगरे वह्निः पृष्ठे भानु रात्रौ चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते यावदवित्तोपार्जनसाक्ताः तावन्निजपरिवारो राक्ताः पश्चाद्धावति जर्जरदेहे वार्तां पृच्छति कोऽपि न गेहे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते जटिलो मुण्डीलुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति लोको उदरनिमित्तं बहुकृतशोकः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते भगवद्गीता किञ्चिदधीता गङ्गाजललव कणिका पीता सुहृदपि यस्य मुरारिसमर्चा तस्य यमः किं कुरुते चर्चां भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते अङ्गं गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीराक्तः वृद्धस्तावन् चिन्तामग्नः पारे ब्रह्मणि कोऽपि न लग्नः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते पुनरपि रजनी पुनरपि दिवसः पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते
नारीस्तनभर नाभिनिवेशम् मिथ्या माया मोहावेशम् एतन्मांस वसादिविकारम् मनसि विचारय वारं वारं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कस्त्वं कोऽहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वमसारम् विश्वं त्यक्त्वा स्वप्नविचारम् भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते गेयं गीता नाम सहस्रम् ध्येयं श्रीपति रूपमजास्त्रम् नेयं सज्जन संगे चित्तम् देयं दीनजनाय च वित्तम् भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते सुखतः क्रियते रामा भोगाः पश्चाद्धन्त शरीरे रोगाः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते रथ्याचरपट विरचितकण्ठः पुण्या पुण्यविवर्जितपन्थः नाहं न त्वं नायं लोकस्तदपि किमर्थं क्रियते शोकः भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते कुरुते गङ्गा सागरगमनं व्रतपरिपालन अथवा दानं ज्ञानविहीन सर्वमतेन मुक्तिं भजति न जन्मशतेन भज गोविन्दं भज गोविन्दं गोविन्दं भज मूढमते श्रीशङ्कराचार्य विरचितं चरपटपञ्जरिका स्तोत्रं शङ्कराचार्य चरणार्पणमस्तु।